सर्वान्तराजाय सर्वस्तोमोतिरात्रवत्तमः भवति सर्वस्याप्यै सर्वस्य दित्यै सर्वमेव तेनाप्नोति सर्वं जयति सप्रथसभां मे गोपाय ये च सभ्याः सभासदः तानीन्द्रियावतः कुरु सर्वमायुरुपासत अहे पुत्र्यमन्त्रं मे गोपाय यमृषयस्त्रयिविता विदुः ऋचः सामानि यजूकुंषि साहि श्रीरमृता सताम् भद्रं कर्णेभिः शृणुयामदेवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्पृष्टुवागुंसस्तनूभिः यथैव देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् कल्हारोत्सव पल्लवोत्सव पवित्रोत्सव वसन्तोत्सवादि विविध महोत्सवाः निरुपद्रवाः निरवच्छिन्ना नित्यानुष्ठिताश्च भुजासुरिति भवन्तो महान्तो अनुगृह्णन्तु अद्यानुष्ठितेन चतुस्थानार्चनादि पुरस्सर महायज्ञादिना अष्टोत्तरशतसंख्याक श्रीमद्भागवत पारायणादिना च अखिलहेय प्रत्यनीकः समस्त कल्याण गुणागरः सर्वमंगल विग्रहः श्री लक्ष्मी वेंकटेश्वर सुप्रीतः सुप्रसन्नो वरदो भूत्वा विदित श्रीमद्वेद मार्ग प्रतिष्ठापनाचार्यो भय वेदांताचार्याणां श्रीमतां श्री रंगदेशिक स्वामिनां तत्कर कमल संजातानां श्रीमतां श्री रंगाचार्य स्वामिनां च मंगलाशासनपूर्वकं श्रीमत्परमहंसेत्यादि विविध भूति विशेषण भूषितानां अनंत श्री विभूषितानां परमहंस परिव्राजकाचार्याणां श्रीमतां श्री चिन्नजीयर स्वामिनां एवमेव शठकोपजीयर स्वामिनां च मंगलाशासनपूर्वकं श्रीमतां अनंत श्री विभूषितानां साधु शिरोमणिनां बालकृष्ण महाराजानां च प्रत्यक्ष पर्यवेक्षणे प्रवर्तमानेऽस्मिन् अनुष्ठाने भगवान् सर्वात्मकः सुप्रीतः सुप्रसन्नो वरदो भूत्वा आराधकानाम् अर्चक पाचक परिचारक स्थानाचार्य स्थलाचार्यादीनां यजमान सहयजमान मुख्य यजमानादीनां सामान्य यजमानादीनां च सर्वेषां मृत्युजां पारायणकर्तॄणां च सर्वेषां सकुटुम्बानां सपरिवाराणां समित्रवर्गाणां सबान्धवानां च क्षेमस्थैर्य विजय वीर्यायुरारोग्य ऐश्वर्याद्यभिवृद्धिप्रदो भूयादिति भवन्तो महान्तो अनुगृह्णन्तु देशेऽस्मिन् विद्यमानाः सर्वे नदनदीतटाकाः सद्यः सुवृष्ट्या सम्पूर्णा भूयासुरिति भवन्तो महान्तो अनुगृह्णन्तु देशोऽयं निरुपद्रवोऽस्तु सुवृष्टि सुभिक्षो भवतु राजा प्रजा प्रभुः धार्मिको विजयी भवतु सर्वे जनाः सुखिनो भवन्तु समस्त सन्मंगलानि भवन्तु सत्या एता आशिषः सन्तु स्वस्ति प्रजाभ्यः